नमस्कारः। अद्य भारत सर्वकारस्य मानव संसाधन विकास मंत्रालयेन प्रायोजितायां ई पाठशालायां भवतां समेषां छात्राणां मित्राणां च हृदयेन स्वागतं व्याहरामि। अयि भो मित्राणि, अद्य विषयः वर्तते ज्योतिषगणितम्, एवं च पत्रं वर्तते चतुर्थपत्रं सिद्धान्तशिरोमणिः, पर्वशंभवतः पाताधिकारान्तम्। तदनन्तरं पाठः वर्तते त्रयस्त्रिंशः पाठः पातकालज्ञानम्। अयि भो मित्राणि, वस्तुतः सिद्धान्तशिरोमणौ बहवः अधिकाराः सन्ति, यथा मध्यमाधिकारः, अस्पष्टाधिकारः, त्रिप्रश्नाधिकारः, पर्वसंभवाधिकारः, चन्द्रग्रहणाधिकारः, सूर्यग्रहणाधिकारादयः। अनेनैव प्रकारेण मध्यमाधिकारे वस्तुतः मध्यमग्रहाण आनयनं प्रतिपादितं वर्तते। तत्र मध्यमग्रहानयन प्रसंगे यथा मध्यमग्रहानयनं क्रियते तद्वर्तते कल्पकुदिनैः कल्पीयग्रहभगणाः तदा अहर्गणेन किमिति इत्यादिनां वस्तुतः मध्यमग्रहानयनं क्रियते। मध्यमग्रहानयनं कृत्वा स्पष्टाधिकारे ग्रहाणाम् अस्पष्टीकरणप्रक्रिया प्रतिपादिता वर्तते। तदनन्तरं त्रिप्रश्नाधिकारे दिग्देशकालसम्बन्धिप्रश्नाः प्रतिपादिताः सन्ति। तदनन्तरं पर्वसंभवाधिकारे पर्वस्य संभावना वर्तते न वा इत्यस्य मुख्यत्वेन वर्णनं वर्तते। ततः चन्द्रग्रहणे वा चन्द्रग्रहणाधिकारे कानि कानि तत्त्वानि सन्ति शृण्वन्तु दत्तावधानेन। पर्वसंभवाधिकारे वस्तुतः ग्रहणं कदा भविष्यति, कदा न भविष्यति, कियन्मितभुजांशस्य आवश्यकता भवति ग्रहणसंभवार्थम् इत्यनेन प्रकारेण ये प्रश्नाः सन्ति तेषां समाधानं पूर्णतया तत्र तस्मिन्नेव पाठे कृतं वर्तते। तदनन्तरम् अनेनैव प्रकारेण एकः पाठः समायाति पातकालज्ञानम्। वस्तुतः पात्रस्य स्वरूपं शास्त्रेषु बहुधा प्रतिपादितं वर्तते। संहितादिग्रन्थेषु पात्रस्य किं स्वरूपं वर्तते, विविधेषु पुराणेष्वपि पात्रस्य चर्चा समायाति, यथा सकृष्णो दारुणवपुर्लोहिताक्षो महोदरः, सः पातः दारुणः वर्तते, लोहिताक्षः वर्तते, यस्य उदरः महान् वर्तते, तादृशः कालः तादृशः पातस्य चर्चा प्रायशः सर्वासु सिद्धा संहितादिग्रन्थेषु सर्वेषु सिद्धा संहितादिग्रन्थेषु प्रतिपादितं वर्तते। अनेनैव प्रकारेण पुराणेष्वपि अस्य चर्चा मुख्यत्वेन समायाति। अतः एतादृशः यः खलु पातः वर्तते तादृशपातस्य चर्चा अस्मिन् पाठे वयं करिष्यामः। अयि भो मित्राणि, अत्र मुख्यत्वेन समायाति पातस्य कालज्ञानम्, अर्थात् पातस्य पतनं कदा भविष्यति, अयं पातः कदा पतिष्यति अस्माकं ज्योतिषशास्त्रानुरोधेन इत्यस्य वर्णनं पाठेऽस्मिन् भविष्यति एव। यथा भवन्तः जानन्ति एव, कस्यापि पाठस्य वा किमपि कार्यस्य कानिचित् उद्देश्यानि भवन्ति। उद्देश्यं विहाय न कोऽपि मन्दोऽपि मूढोऽपि जनः कस्मिन्नपि कार्ये उद्यतो भवति। तदा वयं सुबुद्धाः गणकाः कथं कस्मिन्नपि कार्ये वा अस्य पाठस्यैव अध्ययने उद्यतो भविष्यामः। अतः इत्थम् उक्तमपि वर्तते, प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते, अर्थात् प्रयोजनं विहाय मन्दस्यापि प्रवृत्तिः कस्मिन्नपि कार्ये न भवति। वस्तुतः किं भवति, कस्यापि कार्यस्य पाठस्य वा काञ्चित् दृष्टानि उद्देश्यानि भवन्ति, काञ्चित् अदृष्टानि उद्देश्यानि भवन्ति एव, येषां परिपूर्तिः अध्ययनेन सम्भवति। अत्र पाठस्य यानि मुख्योद्देश्यानि सन्ति, अर्थात् पाठस्यास्य अध्ययनेन केषां उद्देश्यानां परिपूर्तिः भवति, तेषां चर्चा मया अत्र क्रियते। अत्र यत् खलु प्रथमम् उद्देश्यं वर्तते, ज्योतिषशास्त्रे पातस्य किं स्वरूपं वर्णितं वर्तते इति प्रतिपादयितुम् अर्हो भविष्यति। अर्थात् पातस्य गणितीयं स्वरूपं केन प्रकारेण भवति, केन प्रकारेण क्रान्तिनाडीवृत्तयोः यथा शम्पातः पातपदेन भीतो भवति तस्य किं स्वरूपं वर्तते, क्रान्तिस्वाम्योनां पातः यथा लक्षणं प्रतिपादितं वर्तते तदा अस्य लक्षणस्य किं स्वरूपं भवति, अनेन प्रकारेण, तथा च पातस्य पौराणिकं स्वरूपं कीदृशं वर्णितं वर्तते, अस्य स्वरूपं कीदृशं वर्तते, अस्यापि वर्णनं पाठेऽस्मिन् भविष्यति, एवं च इति ज्ञात्वा पातस्य स्वरूपविषये प्रतिपादयितुम् अर्हो भविष्यति। तदनन्तरं यत् खलु अपरम् उद्देश्यं वर्तते, पातस्य कालसाधने प्रवीणः भविष्यति,
वस्तुतः पाठस्यास्य इयमेव आवश्यकता वर्तते यत् केन प्रकारेण पातकालस्य साधनं भवेत् इत्यस्य ज्ञाने प्रवीणा भविष्यति, पातकालस्य संसाधने प्रवीणा भविष्यति। तदनन्तरं यत् खलु अपरम् उद्देश्यं वर्तते, पातस्य संहितास्कन्धे किं स्वरूपं वर्णितं वर्तते इति सम्यक्तया ज्ञास्यति। मित्राणि, यथा भवन्तः जानन्ति एव, सिद्धान्तस्कन्धे मुख्यत्वेन गणितमाध्यमेन ग्रहाणाम् आनयनं क्रियते, एवं च संहितास्कन्धे तस्य ग्रहस्य अस्मिन् पाञ्चभौतिके जगति किं प्रभावम् आपतति तथा च मानवजीवने के प्रभावाः भवन्ति इत्यादिकानां विविध विषयाणां वर्णनं संहितास्कन्धे भवति चेत् मानवानाम् आधारं गृह्यते तदा किं भवति, मानवाधारेण फलस्योपपत्तिस्तु भूरास्कन्धे क्रियते। अनेनैव प्रकारेण संहितास्कन्धे समग्रत्वेन यदा विचार्यते तदा संहितास्कन्धस्य आवश्यकता समापतति अस्मिन् जगति। अतः संहितास्कन्धे पातस्य किं स्वरूपं वर्णितं वर्तते, जगति किं फलं भवति इत्यस्यापि चर्चा अस्मिन् पाठे भविष्यति, एवं च अयं पाठः ज्ञात्वा तत्र पातस्य स्वरूपवर्णने स छात्रः दक्षः भविष्यति, गणितरीत्या पातकालसाधनस्योपपत्ति प्रतिपादने क्षमः भविष्यति। वस्तुतः ज्योतिषशास्त्रे शास्त्रमिदं ज्योतिषशास्त्रं तु उपपत्तिप्रधानं वर्तते, अर्थात् का युक्तिः वर्तते, केन युक्त्या अत्र पातकालस्य संसाधनं क्रियते इत्यस्यापि प्रतिपादने क्षमः भविष्यति। तदनन्तरं वर्तते पातकाले कृत्याकृत्यविवेके प्रवीढः भविष्यति, अर्थात् वस्तुतः स्पर्शकालान् मोक्षपर्यन्तकालखण्डः किं भवति, यत् स तु स्थितिकालः भवति, स्थितिकाले किं करणीयं वर्तते, किं न करणीयं वर्तते इत्यादिकानां समेषां प्रश्नानाम् उत्तरं दातुं समर्थः भविष्यति, अर्हः भविष्यति च। मित्राणि, प्रथमं हि किं नाम पातः इत्यस्मिन् प्रसङ्गे पातयति लोकानाम् अमङ्गलम् इति पातः, अर्थात् यः लोके अमङ्गलानां पतनं करोति स तु पातपदेन अभिहितो भवति। वस्तुतः पातस्योपलब्धिः कदा भवति, दत्तावधानेन शृण्वन्तु। वस्तुतः किं भवति, अस्मिन् गणितस्कन्धे प्रथमं तावत् त्रिप्रश्नाधिकारोक्तरीत्या ग्रहाणाम् आनयनं क्रियते, तदनन्तरं तु एतस्योपपत्तिः कदा भवति, क्रान्त्योः साम्यवसादेव, अत एव क्रान्तिसाम्यम् अपि अपरं नाम भवति इति उक्तमपि वर्तते। पातो नाम रविन्दुकेन्द्रजनिता क्रान्त्योः समत्वं द्विधा, अनेन प्रकारेण अत्र अग्रे किं कथयति, असौ गोलस्थितिभेदतो निगदितो गोलज्ञवर्यैस्ततः, गोलैक्येन भेदतोऽत्र कथितः पातो व्यतिपातः चैवं वैधृतसंज्ञकोऽयेन समे गोलप्रभेदे भवेत्। अनेन प्रकारेण क्रान्तिसाम्यं गोलभेदेन द्विधा उच्यते। यदार्को अहोरात्रवृत्ते रविचन्द्रयोः बिम्बकेन्द्रे तिष्ठतः तदा व्यतिपातसंज्ञकः पातो भवति, यदा च नाडीवृत्तात् भिन्नभिन्नभागगतयोः रविचन्द्रयोः क्रान्तिसाम्यं तदा वैधृतसंज्ञकः पातो भवति। कथयति भास्करः स्वकीयग्रन्थे सिद्धान्तशिरोमणौ, व्यतिपातो येन भेदे गोलैकत्वेर्कचन्द्रयोः क्रान्त्योः साम्ये वैधृत एकायनेन्य दिगप्पक्रमसमत्वे, अस्य पौराणिकं स्वरूपं यथा वर्णितं वर्तते, स कृष्णो दारुणवपुर् लोहिताक्षो महोदरः सर्वारिष्टकरो रौद्रो भूयो भूयः प्रजायते। अर्थात् पातस्य स्वरूपं कीदृशं वर्तते, दत्तावधानेन शृण्वन्तु। अस्य वर्णः कृष्णवर्णः वर्तते, दारुणवपुः वर्तते, रक्तनेत्रं वर्तते, पृथूदरश्च वर्तते, अयं पातः चराचराणाम् अनिष्टकरः प्रतिमासे जायते। अस्य शुभाशुभत्वस्य प्रसङ्गे यथा प्राक्तनानां मतं वर्तते यत् तुल्यांशुजालसम्पर्कात् तयोस्तु प्रवाहतः तद्दृक्रोधभवो वहने लोकाभावाय जायते, अर्थात् रविन्दोः तुल्यक्रान्तिकालिकयोः तुल्यकिरणानां परस्परसंयोगात् उभयोः क्रोधोद्भव अग्निरुत्पातः प्रवहवायुना प्रेरितः लोकानाम् अमङ्गलाय भवति। तादृशः पातस्य सम्भवासम्भवस्य चर्चा पूर्वपाठे कृता वर्तते।
अस्मिन् पाठे वयं पातस्य कालसाधन विषये पठिष्यामः। श्रवन्तु, वस्तुतः यथा मया उक्तं यत् पातस्य द्विविधपातस्य चर्चा समायाति, अत्र बीजरूपेण अस्य चर्चा मया क्रियते। कथं वस्तुतः नाडीक्रान्तिवृत्तयोः सम्पातोऽपि पादपदेन अभिहितो भवति, ध्यातव्यमिदं वर्तते। वस्तुतः किं भवति, ध्रुवात् नवत्यंशैः विहितं वृत्तं नाडीवृत्तं भवति, तथा च ध्रुवात् जिनांशैः कदम्बतारा भवति, तस्मात् कदम्बस्थानात् नवत्यंशैः विहितं वृत्तं क्रान्तिवृत्तं भवति। नाडीक्रान्तिवृत्तयोः पृष्ठीयकेन्द्रयोः भिन्नत्वात् वस्तुतः अनयोर्योगः अवश्यं भावी भवति। अतः अनयोर्योगः प्रथमं तावत् एकस्थाने भवति, तदा 80-100 द्वितीयः पातः सम्भवति। प्रथमं तावत् मेषसम्पातः, द्वितीयं तावत् द्वितीयः तावत् तुलासम्पातः सम्भवति इति। अनेनैव प्रकारेण अस्य पातस्यापि चर्चा सिद्धान्तस्कन्धे प्राप्यते, एवं च ग्रहाणां चेत् क्रान्तिसाम्यं भवेत् तदैव पातस्यापि चर्चा भवति। अत्र क्रान्तिसाम्यं कदा भविष्यति, क्रान्तिसाम्यस्य कालसाधनं कदा भविष्यति, कदा अयं पातः आपतिष्यति इत्यस्यापि चर्चा अत्र वयं करिष्यामः। पाठस्यास्य अध्ययनात् पूर्वं कानिचित् पारिभाषिकपदानि सन्ति, येषां ज्ञानम् अवश्यमेव करणीयम्। अत्र पारिभाषिकपदानां ज्ञानं विना वस्तुतः पाठस्यास्य सम्यक्तया बोधो न भविष्यति, अतः अत्र पारिभाषिकपदानां चर्चा मया अत्र क्रियते। शृण्वन्तु, प्रथमं पदं वर्तते व्यतिपातः। एकगोले भिन्नायनगतयोः रविचन्द्रयोः क्रान्तिसाम्यं व्यतिपातसंज्ञको भवति। वैद्यतिः किं भवति, एकायनभिन्नगोलगतयोः सूर्यचन्द्रयोः क्रान्तिसाम्यं वैधृतिसंज्ञया अभिहितो भवति। तदनन्तरं वर्तते क्रान्तिः। ध्रुवप्रोतवृत्ते नाडीक्रान्तिवृत्तयोः अन्तरं क्रान्तिसंज्ञकं भवति। इयं क्रान्तिः मध्यमा क्रान्तिः भवति, ध्रुववेदात् द्विधा समायाति, अस्यापि चर्चा मया पूर्वे पाठे कृतं वर्तते। वस्तुतः मध्यमा क्रान्ति स्फुटाक्रान्ति भेदात्। तदनन्तरं वर्तते गोलः। ध्रुवस्थानान्वत्यंशैः विहितं वृत्तं नाडीवृत्तं भवति। इदं वृत्तं भूगोलस्य भूगोलस्य वा समानभागद्वयं करोति। नाडीवृत्तात् उत्तरे किं भवति, उत्तरगोलः, तथा च दक्षिणे किं भवति, दक्षिणगोलः। तत्र पश्यन्तु तावत् अस्य अस्पष्टस्वरूपं किं भवति, कीदृशं भवति अस्मिन् चित्रे। किं क्रियते, यत् खमध्ये ध्रुवयोर्गतं यद्वृत्तं भवति तत्तु याम्युत्तरवृत्तं भवति। याम्युत्तरवृत्तं तु प्रत्येकस्थानस्थानां कृते भिन्नं भिन्नं भवति। नाडीवृत्तं किं केन प्रकारेण निर्मीयते, ध्रुवात् नवत्यंशैः विहितं वृत्तं नाडीवृत्तं भवति। वस्तुतः ध्रुवस्यापि चलनं भवति, परञ्च ध्रुवस्थानस्य चलनं कदापि न सम्भवति इति तु प्राचीनानाम् अर्वाचीनानामपि मतं वर्तते। अर्थात् ध्रुवस्थाने यो हि नक्षत्रं समापतति वा आगच्छति, तस्य ध्रुवतारा इति संज्ञा क्रियते। आधुनिकास्तु इत्थमेव भणन्ति। अतः ध्रुवस्थानात् अत्र न कथितं वर्तते यत् ध्रुवनक्षत्रात् विहितं वृत्तं नाडीवृत्तं भवति। अत्र कथयति आचार्यः यत् ध्रुवस्थानान्नवत्यंशैर्नाडीवृत्तं तदुच्यते, अर्थात् ध्रुवस्थानात् निर्मितं वृत्तं नाडीवृत्तं भवति। अतः ध्रुवस्य अचलनत्वात् किं भवति, ध्रुवस्य अचलत्वात् नाडीवृत्तमपि अचलत्वं स्वीक्रियते, नाडीवृत्तस्यापि अचलत्वं स्वीक्रियते। अतः इदमेव नाडीवृत्तं विश्ववृत्तं कालवृत्तं निरक्षवृत्तम् इत्यादिना विविधाख्याभिरपि गोले अभिहितो भवति। इदमेव नाडीवृत्तं किं करोति, भूगोलस्य भूगोलस्य वा समानभागद्वयं करोति। चेत् भूगोलस्य भूगोलस्य वा इदं वृत्तं भागद्वयं करोति, तदा मेषादि षड्राशयः नाडीवृत्ताद् उत्तरे स्थिताः भवन्ति। तदनन्तरं तुलादिमीनान्तं षड्राशयः नाडीवृत्ताद् दक्षिणे स्थिताः भवन्ति। यदा सूर्यः पर्यटन् मेषादौ आगच्छति, एवं च कन्यान्तं सञ्चरति, तदा तस्य स्थितिः उत्तरगोले वक्ष्यते। यदा सूर्यः पर्यटन् तुलादौ गच्छति, एवं च मेषे वृश्चिकरासौ सञ्चारपूर्वकं पुनः मीनान्तम् आगच्छति, तदा तस्य सञ्चारः कुत्र स्वीक्रियते, दक्षिणगोले। कथं, प्रथमं तावत्
उत्तरगोले नाडीवृत्ताद् उत्तरे स्थितोऽस्ति, दक्षिणगोलः नाडीवृत्ताद् दक्षिणे गच्छति। पश्यन्तु तावत् वृत्तचित्रविधं येनानुरोधेन पाठस्यास्य सम्यक्तया बोधः भविष्यति। अस्मिन् वृत्तचित्रे किं भवति, किं प्रदर्शितं वर्तते? प्रथमं तावत् पातसंज्ञा, अर्थात् पातस्य कथं पातसंज्ञा इति क्रियते। यथा पूर्वमेव मया उक्तं, पातयति लोके अमङ्गल, पातयति लोके अमङ्गलानाम् इति पातः। पातस्तावत् लोके अमङ्गलानां वर्षणं करोति। तदनन्तरं वर्तते पातभेदः, ततः पातसम्भवासम्भवज्ञानं, ततः पातकालज्ञानं, ततः पातस्थितिकालज्ञानं, तदनन्तरं स्थितिफलानि च, अर्थात् स्थितिकाले किं करणीयं भवति, किं न करणीयं भवति। तदनन्तरम् अत्र पातकालस्य संसाधनार्थं मूलश्लोकः यथा शास्त्रे दत्तमस्ति तस्यापि चर्चा मया अत्र क्रियते। तत्क्रान्त्योरेकदिशो रनन्तरमैक्यं भिन्नदिशोः कार्यं व्यतिपाताख्ये तदन्यथा वैद्यते प्रथमत्वं। गतगम्येष्टभिरविन्दुपातान् प्रचाल्य साध्यो नयः आद्यन्यकालयोरपि यदि गम्यं लक्षणं गतं यदि वा। आद्यन्ययोस्तदान्तरमतोऽन्यौ सैक्यं च तेन हताः आद्यगुणा नाड्यो सकृदिष्टाः अस्पष्टास्युरेव मेतासु। चक्रार्धं चक्रकालाद् गतगम्यं पातानाम् आद्यवशात्। अत्र अस्य श्लोकस्य सरलार्थः अत्र मया सम्पस्थाप्यते। दत्तावधानेन शृण्वन्तु। व्यतिपातसाधने सूर्यचन्द्रयोः क्रान्त्योः एकदिक्त्वे अन्तरम् एवं च भिन्नदिक्त्वे सति योगः कार्यः। वैधृतिसाधने अस्य विपरीतं कार्यम्, अर्थात् सूर्यचन्द्रयोः एकदिक्त्वे धनं कार्यं, योगः कार्यं, तथा च भिन्नदिक्त्वे अन्तरं कार्यम् इति। तस्मात् यत् कालमवाप्यते तस्य प्रथमसंज्ञा भवति। पुनः गतगम्यपाते इष्टघटिकायाः कल्पनां कृत्वा तेन यातैस्य नाडी गुणिताद्विभुक्तिः इत्थं यदा सूत्रमुक्तं वर्तते तेन विधिना सूर्यचन्द्रपातानां तात्कालिकीकरणं कार्यम्। एतैः तात्कालिकग्रहैः यत् क्रान्त्यन्तर्योगः वा भवति अस्य अन्यसंज्ञा इति क्रियते। आभ्याम् आद्यन्याभ्यां चेत् गतागतपातयोः लक्षणज्ञानमभीष्टं तदा अनयोः अन्तरं कार्यम्। अनेनैव प्रकारेण किं भवति वा, एकेन गतस्य ज्ञानम् अन्येन गम्यस्य ज्ञानमभीष्टं तदा अनयोर्योगः कार्यः। इदं योगान्तकालम् आद्यगुणित इष्टघटिकाभिर्विभज्य यत् फलमवाप्यते तत् इष्टघटिका परिकल्प्य अन्यस्य साधनं कार्यम्। अनेन प्रकारेण आद्यन्याभ्यां सकृत्कर्मणा इष्टघटिकायाः साधनं क्रियते। अत्र इष्टघटिकायाः साधनम् अनेन प्रकारेण चेत् भवति तत्र तदा अत्र का युक्तिः वर्तते, कथम् आचार्यभास्करः इत्थं सूत्रं प्रतिपादितम्। अतः उपपत्तिप्रसङ्गे संक्षेपेण विचार्यते मया। वस्तुतः चक्रार्धकाले क्रान्तिसाम्यस्य गतित्वं किल ज्ञातम्। इदानीं तत्कालज्ञानान्समाद्यैः आचार्यैः उपायः कल्पितः। तत्क्रान्त्योः अन्तरं परम् एकदिशोर्व्यतिपातयोगे च, यथा सर्वे जानन्ति व्यतिपात एकगोलस्योरेव भवति, अतः तत्क्रान्त्योः अन्तरं कृतम्। तत्क्रान्त्योः अन्तरं स यत्र तत्र स्थितयोरपि चन्द्रार्कयोः याम्युत्तरान्तराभावः तयोर्द्युरात्तवृत्तयोः अन्तरम् अत्र इत्यर्थं समायाति। यदा पुनश्चन्द्रक्रान्ति सरेणान्यगोलं नीतः तदा क्रान्त्योर्योगः कृतः, यतः चन्द्रस्य अन्यगोले अहोरात्रवृत्तम्, अर्कस्यान्यगोले च। एकस्य स्वक्रान्त्यानुत्तरतो अन्यस्य स्वक्रान्त्यदग्रे दक्षिणतो, अतस्तयाहोरात्रवृत्तयोः अन्तरं तत् क्रान्तियोगेनैव भवति इति तु उपपन्नं भवति। तत्क्रान्त्योः एकदिशोः अन्तरम् ऐक्यं भिन्नदिशोरिति च भवति। यदार्कस्य अहोरात्रवृत्तं तदेव, यदा चन्द्रस्य अहोरात्रवृत्तं भवति तदा व्यतिपातसंज्ञकः भवति च। पुनः विश्वनमण्डलात् उत्तरतो दक्षिणतो वा यावत् अन्तरेण रवेरहोरात्रवृत्तं तावतैवान्तरेण विश्ववृत्तात् अन्यदिशि यदेन्दोः अहोरात्रवृत्तं भवति तदा वैधृतिनाम योगः समायाति इति तु गणितस्कन्धे कथितं वर्तते। अत्र किल
दक्षिण गोले रवि वर्तते तदा तस्य क्रांत्यग्रे स्वाहोरात्र वृत्तम निवेश्य तस्मिन् मंडले यदि चंद्रो भवति तदा वैद्यति संज्ञकः पातः। यदा पुनः चक्रकालिकः चंद्रः उत्तर गोले किल वर्तमानः सोत्तर क्रांते रलपत्वात् तस्मात् अहोरात्र वृत्त दक्षिणतः अन्यस्मिन् अहोरात्र वृत्ते भ्रमति तदा तयोः वृत्तयोः अंतरं कथं ज्ञायते। श्रृण्वन्तु तदर्थं रवेर दक्षिण क्रांति तुल्यंतरे विश्वन मंडलाद उत्तरस्तद्वृत्तं निवेश्य अवशिष्ट कालिकस्य चंद्रस्य यदन्य अहोरात्र वृत्तं तच्चंद्रस्योत्तर क्रांतेः अग्रे अतः चंद्रस्योत्तर क्रांते रवेर दक्षिण दक्षिण क्रांतेश्च यदंतरं तत्तयोर्वृत्तयोः अंतरं भवति। अत्र यदि विक्षेपेण दक्षिण गोलं नीतः तदा चंद्रस्य ध्रुवक्रांतिर दक्षिणा वर्तते अत्रेष्टकालिकस्य चंद्रस्य यदन्य होरात्र वृत्तं तदा तस्योत्तरे निवेशितस्य अहोरात्र वृत्तस्य चांतरं तयोः क्रांत्योर योगो भवति। अत उक्तं यदन्यथा तदन्यथा वैद्यत इति एवं तत्क्रांत्योः अंतरं प्रथमसंज्ञं कल्पितं अस्य क्रांत्यंतरस्य अपचीयमानस्य यदा अभावः तदा क्रांतिसाम्यं भवति। अत्र च तदपचीयस्य अपीयत्ता कर्तुं न शक्यते। अतः इष्टकालिकघटिकाभिचालितयोः चन्द्रार्कयोः क्रांत्यंतरं उक्तप्रकारेण पुनः कृतं तस्य अन्य संज्ञा कृता आचार्येण। ततः तयोः आद्यन्ययोः अंतरं स तावतीनां घटिकानां सम्बन्धे क्रांत्यंतरस्यापचयः अतस्तयोः अंतरं कृतं। परं यद्यान्ययोः कालयोः गतं गम्यं वा लक्षणं तदैव यदा किलाद्य काले गतगम्य अन्य काले गम्यं तदा प्रथमक्रांत्यंतरम् अपचीयमानस्वभावं प्राप्य पुनरुपचितम् अतः तत्राद्यन्ययोर् योगो वृत्ते सत्यंतरं कृतं भवति। अतो अनुपातः क्रियते। यद्येतावता क्रांत्यंतर अपचीयेन इष्टघटिका लभ्यन्ते तदा प्रथमतुल्येन कियत्यतः इत्यतः इष्टघटिका गुणे प्रथम आद्य अन्य अंतरभक्ते या घटिका लभन्ते ता अस्फुटासन्ना भवन्ति यतः प्रतिक्षणं क्रांतिचलं समं न भवति इति सर्वे जानन्ति एव। वस्तुतः किं भवति क्रांति कदाचित् अपचीयते कदाचित् उपचीयते च क्रांतिः कदापि यदा कदा वर्धते यदा कदा क्षीयते च अस्य चर्चा वस्तुतः त्रिप्रश्नाधिकारे सम्यक्तया कृतं वर्तते। अतः ताभिर्घटिकाभिः असकृत्कर्मणा अस्फुटाः कर्तुं युज्यन्त इति अनेन प्रकारेण सर्वम् उपपन्नं भवति। अत्र उदाहरणत्वेन विशदत्वेन पश्यामः। तत्र नवभागाधिकं राशिद्वयम् अर्थात् द्विराशिः सूर्यस्य स्थिति वर्तते वृषे नवमे अंशे भागेन ऊनं राशित्रिभं राशि अत्र किं भवति यत् द्विराशिः ऊनविंशति अंशः ऊनत्रिंशत् अंशः। अनेनैव प्रकारेण एकविंशति भागाधिकं त्रिभपातस्य स्थितिः समायाति। किं यत् मिथुने अस्य पातस्य स्थितिः कुत्र वर्तते मिथुने कियन्मिते अंशे तदा एकविंशति अंशे एते तत्कालिका एव कल्पिताः। यतो हो अनयोः रविचन्द्रयोः सायनांशयोर्योगे सार्धं भवति भार्धं भवति। रविः द्विराशिः विंशति अंशः चन्द्रः त्रिराशिः दश अंशः अतः व्यतिपातेन अत्र भवितव्यम्। अत्र रवेः तावत् गोलायनसन्धिः एकादश ऊनविंशति अनेनैव प्रकारेण द्वि तदनन्तरम् ऊनविंशति एकादश तदा चन्द्रस्य साधितौ अनेन प्रकारेण उदाहरणे चन्द्रः द्विराशि ऊनत्रिंशद् अंशः अस्यासन्नो यो अयनसन्धिः स गृह्यते। स्वायनसन्धाबिन्दोः क्रान्ति इति सन्धितुल्यं विधुं प्रकल्प्य साधिता अस्फुटाः क्रान्ति सप्तदशाधिकानि चतुर्दशशतानि अथ तात्कालभास्करक्रान्तिः इति अर्थात् तत्कालिकी भास्करक्रान्तिः या वर्तते सा वर्तते एकचतुः एकसप्तमितं यस्मिन् काले शशि स्वायनसन्धितुल्यो जातो भविष्यति तत्र काले यावान् रविः स तत्कालभास्करः।
अत्रायन संधि चंद्रात ऊने अतः प्रागेवायन संधिस्थो जातः सच कियता कालेन इति अत्र विधोः स्वायन संधेश्चान्त्यंतर कलाश्चंद्रभुक्त्या भाज्याः लब्ध दिनैः स्वसंधिस्थो जातो भविष्यति वेति वेदितव्यम्। अत्र उदाहरणे विधोः स्वायन संधेश्च किं भवति अन्तरे भागाः विंशति अंशाः तत्र विंशति अंशाः त्रयोविंशति कला एषां कलाः चंद्रभुक्त्या भाज्या अत्र किं भवति चंद्रभुक्तिः सुखार्थं ख वसु मुनिमिताः कल्पिताः अत्र ख इत्युक्ते शून्यं वसु इत्युक्ते अष्ट मुनि इत्युक्ते सप्त सप्त अष्ट शून्य कल्पिताः रवेश्च भुक्तिः षष्ठी कलात्मिका परिकल्पिता वर्तते। अत्र चंद्रभुक्त्या ताः कला भक्ता लब्धमेकं दिनं घटिकाश्चतुस्त्रिंशत् इति तु समायाति एतावता कालेन विधु स्वायन संधिस्था पूर्वमेव जातः अतो नेन कालेन चालितो रविः अयं तत्काल भास्करः द्विराशिः सप्त अंशः षड्विंशति कला अस्य क्रांति किं भवति यत् क्रांति दशाधिकानि चतुर्दश शतानि एतन्मितमानस्य क्रांतिः कियन्मितं भविष्यति यत् एक चतुः एक शून्य अस्याः सकाशात् स्वायत संधि क्रांतिरियम् अधिका तु अस्ति अतः क्रांति साम्यं वर्तते। अत्र किञ्चित् विशेषः वर्तते शृण्वन्तु शिष्याधिविरुद्धिततन्त्रे किं वर्णितं वर्तते यत् सूर्यापमादोजपदोद्भवाच्चेत् युग्मादिदश्चन्द्रमसोलघीयान् अपक्रमः स्यान्नतदास्ति पातः तदन्यश्चात्तेपमयोः समत्वम् इत्यनेन लक्षणेन क्रान्तिसाम्यभावः सिद्ध्यति। तथा ब्रह्मगुप्तस्य पक्षेपि त्रिनवगृहेन्दुक्रान्तिः मेषतुलादौ दिवाकरक्रान्तेः ऊनं यावद् भास्वत् भावो अन्यथा चेति लक्षणेन तथा च सिद्धान्तशेखरे किमुक्तं वर्तते त्रिनवभवनजाता क्रान्तिरिन्दोर्यदाल्पा दिनकृतदपमः स्यान् मेषजूकादिजातात् न हि भवति तदा च क्रान्तिसाम्यं रविन्दोर्नियतमितरश्रेयत्वे जायते सम्भवोऽस्य लक्षणेन किं भवति लक्षणेन तथा रवे रोज पदक्रान्ते चन्द्रयुग्मपदोद्भवा अनेन प्रकारेण उक्तं वर्तते पश्यन्तु तावत् अग्रिमे किं भवति यत् अत्र लक्षणेन यथा उक्तं वर्तते किं भवति अत्र तात्कालिकयोः अपक्रमो साध्य इति साधितौ चन्द्रार्कयोरपक्रमौ सूर्यः द्विराशिः नव अंशः चन्द्रः द्विराशिः ऊनत्रिंशद् अंशः अनेनैव प्रकारेण पातः किं भवति पातस्य स्थितिः मिथुने कर्कराशौ एकविंशति अंशरे अंशे भवति इति इन्दुः शमपदे वर्तते तस्य क्रान्तिर्लघ्वी भविष्यति अतोऽत्र यातः पातः स च कियता कालेन तदर्थं तत्क्रान्त्योः एकदिशोः अन्तरम् इत्यादि सूत्रं वर्तते अतस्तयोः क्रान्त्योः अन्तरराशयोः अन्तरं कृतम् यदि भिन्नदिशौ भवतः तदैक्यं कार्यम् अनेन प्रकारेण व्यतिपाते वैद्यते तु अन्यथा क्रियते तदन्तरम् ऐक्यं वा प्रथमसंज्ञकं भवति तच्चान्नष्टम् स्थाप्यम् तथा तत्र जातः प्रथमः द्विनवति अनेन प्रकारेण तत्क्रान्त्योः एकदिशोरित्यादिनाज्ञः साध्यः गतः गम्येश्च घटिभिः इन्दुपातान् प्रचाल्य एतदुक्तं भवति कतिविदिष्टघटिकाः कल्प्याः ताश्च गते पाते गताः गम्ये पाते गम्याः ताभिर्घटिकाभिर्यातैश्च नाडी गुणतादिभुक्ति इत्यादिना तत्र यथा उक्तं वर्तते रविन्दुपातस्य तत्कालिकः कार्य तथात्र कल्पिताः इष्टघटिकाः षष्ठी आभिकृताः तत्कालिकाः एक अष्ट अष्ट शून्य चन्द्रस्तु अस्य अनेनैव प्रकारेण चन्द्रस्यापि स्वरूपं समागच्छति पातस्यापि स्वरूपं गच्छति ततः तात्कालिकयोः अपक्रमौ साध्यौ इत्यादिना गतगम्यस्यावलोकनं क्रियते पश्यन्तु पुनरत्रापि पातः गतः अथ क्रान्त्योः एकदिशोः कृतम् अन्तरं जातो अयम् अन्यः तदनन्तरम् आद्यान्यकालयोरपि यदि गम्यं लक्षणं गतं वेति तदा तयोः आद्यन्ययोः किं भवति तदा अस्यापि आनयनम् अनेनैव प्रकारेण क्रियते
साध्यमानयोः द्वयोरपि यदि गतं गम्यं लक्षणं भवति अथवा द्वयोरपि गतं तदान्ययोः तदा आद्य अन्ययोः अन्तरं कार्यम् अन्यथा तदा ऐक्यं तेनान्तरेण ऐक्येन वा इष्टघटिकाः भाज्याः आद्येन गुणिताः तत्र यल्लभ्यते तद्घटिकादिकं गृह्यते ता इष्टघटिकाः प्रकल्प्य पुनः अन्यः साध्यः आद्यः पूर्ववत् एव भवति तेन पूर्वानीतेन आद्येन पुनर आनित्य आनीतेन अन्येन च पुनः इष्टघटिकाः साध्या एवं प्रकारेण असकृतविधिना स्थिराः भवन्ति ता इष्टघटिकाः ध्रुवाः भवन्ति च अनेनैव प्रकारेण पाठेऽस्मिन् एते विषयाः प्रतिपादिताः सन्ति अत्र अयमेव विशेषः वर्तते पुनः चेत् पाठस्यास्य सारान्तरूपेण अध्ययनस्य इच्छा वर्तते तदा दत्तावधानेन शृण्वन्तु पातयति लोकानाम् अमङ्गलान् इति पातः वा क्रान्तिसाम्योनां पातः क्रान्तिसाम्यं गोलभेदेन द्विधा उच्यते यदैक अहोरात्रवृत्ते रविचन्द्रयोः बिम्बकेन्द्रे तिष्ठतः तदा व्यतिपातसंज्ञकोपातः भवति यदा च नाडीवृत्ताद् भिन्नभिन्नगतयोः रविचन्द्रयोः क्रान्तिसाम्यं तदा वैद्यतिसंज्ञकः पातः भवति ध्रुवप्रोते नाडीक्रान्तिवृत्तयोः अन्तरं क्रान्तिः भवति इयं क्रान्तिः मध्यमध्रुवभेदाच्च द्विविधा भवति पातकालस्य साधनं स्थितिकालानयनार्थम् अस्माभिः क्रियते अनेन प्रकारेण अस्य पाठस्य परिपूर्तिः अत्रैव भवति इत्युक्त्वा प्रणमामि विरमामि जयतु संस्कृतं जयतु भारतम्।